अथैकोनचत्वारिंशः सर्गः। ताम् रात्रिमुषितास्तत्र सुवेले हरियूथपाः लङ्कायाम् ददृशुर्वीरा वनान्युपवनानि च समसौम्यानि रम्याणि विशालान्यायतानि च दृष्टिरम्याणि ते दृष्ट्वा बभूवुर्जातविस्मयाः चम्पकाशोकबकुलशालतालसमाकुला तमालवनसञ्छन्ना नागमाला समावृता हिन्तालैरर्जुनैर्नीपैः सप्तपर्णैः सुपुष्पितैः तिलकैः कर्णिकारैश्च पाटलैश्च समन्ततः शुशुभे पुष्पिताग्रैश्च लता परिगतैर्द्रुमैः लङ्का बहुविधैर्दिव्यैर्यथेन्द्रस्यामरावती विचित्रकुसुमोपेतैरक्तकोमलपल्लवैः शाद्वलैश्च तथा नीलैश्चित्राभिर्वनराजिभिः गन्धाढ्यान्यतिरम्याणि पुष्पाणि च फलानि च धारयन्त्यगमास्तत्र भूषणानीव मानवाः तच्चैत्ररथसङ्काशम् मनोज्ञम् नन्दनोपमम् वनम् सर्वर्तुकम् रम्यम् शुशुभे षट्पदायुतम् दात्यूहको यष्टिबकैर्नृत्यमानैश्च बर्हिणैः ऋतम् परभृतानाम् च शुश्रुवे वननिर्झरे नित्यमत्तविहङ्गानि भ्रमराचरितानि च कोकिलाकुलखण्डानि विहङ्गाभिरुतानि च भृङ्गराजाधिगीतानि कुररस्वनितानि च कोणालकविघुष्टानि सारसाभिरुतानि च विविशुस्ते ततस्तानि वनान्युपवनानि च हृष्टाः प्रमुदिता वीरा हरयः कामरूपिणः तेषाम् प्रविशताम् तत्र वानराणाम् महौजसाम् पुष्पसंसर्गसुरभिर्ववौ घ्राणसुखोऽनिलः अन्ये तु हरिवीराणाम् यूथान्निष्क्रम्य यूथपाः सुग्रीवेणाभ्यनुज्ञाता लङ्काम् जग्मुः पताकिनीम् वित्रासयन्तो विहगान् ग्लापयन्तो मृगद्विपान् कम्पयन्तश्च ताम् लङ्काम् नादैः स्वैर्नदताम् वराः कुर्वन्तस्ते महावेगा महीम् चरणपीडिताम् रजश्च सहसैवोर्ध्वम् जगामचरणोत्थितम् वृक्षाः सिंहाश्च महिषा वारणाश्च मृगाः खगाः तेन शब्देन वित्रस्ता जग्मुर्भीता दिशो दश शिखरम् तत्त्रिकूटस्य प्रांशु चैकम् दिवि स्पृशम् समन्तात् पुष्पसञ्छन्नम् महारजतसन्निभम् शतयोजनविस्तीर्णम् विमलम् चारुदर्शनम् श्लक्ष्णम् श्रीमन्महच्चैव दुष्प्रापम् शकुनैरपि मनसापि दुरारोहम् किम् पुनः कर्मणा जनैः निविष्टा तस्य शिखरे लङ्का रावणपालिता 10 योजनविस्तीर्णा 20 योजनमायता सा पुरी गोपुरैरुच्चैः पाण्डुराम्बुदसन्निभैः काञ्चनेन च शालेन राजतेन च शोभते प्रासादैश्च विमानैश्च लङ्का परमभूषिता घनैरिवातपापाये मध्यमम् वैष्णवम् पदम् यस्याम् स्तम्भसहस्रेण प्रासादः समलङ्कृतः कैलासशिखराकारो दृश्यते खमिवोल्लिखन् चैत्यः स राक्षसेन्द्रस्य बभूव पुरभूषणम् शतेन रक्षसाम् नित्यम् यः समग्रेण रक्ष्यते मनोज्ञाम् काञ्चनवतीम् पर्वतैरुपशोभिताम् नानाधातुविचित्रैश्च उद्यानैरुपशोभिताम् नानाविहगसङ्घुष्टाम् नानामृगनिषेविताम् नानाकुसुमसम्पन्नाम् नानाराक्षससेविताम् ताम् समृद्धाम् समृद्धार्थाम् लक्ष्मीवान् लक्ष्मणाग्रजः रावणस्य पुरीम् रामो ददर्श सह वानरैः ताम् महागृहसम्बाधाम् दृष्ट्वा लक्ष्मणपूर्वजः नगरीम् त्रिदिवप्रख्याम् विस्मयम् प्राप वीर्यवान् ताम् रत्नपूर्णाम् बहुसंविधानाम् प्रासादमालाभिरलङ्कृताम् च पुरीम् महायन्त्रकवाटमुख्याम् ददर्श रामो महता बलेन
इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 39 सर्गः।